श्री गणेशाय नमः। अथ श्री गणेश अथर्वशीर्षा। हरिः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूप। गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम्। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निसृद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवसकृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनस्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं। ब्रह्माद्या वर्णं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वा
सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महाप्रत्यवायात् प्रमुच्यते। स सर्वविद् भवति, स सर्वविद् भवति य एवं वेद इत्युपनिषत्। अथ श्री कालिका कवचम्। श्री सदाशिव उवाच। कथितं परमं ब्रह्म प्रकृतेः स्तवनं महत्। आद्यायाः श्रीकालिकायाः कवचं शृणु साम्प्रतं। त्रैलोक्यविजयस्यास्य कवचस्य ऋषिः शिवः। छन्दोऽनुष्टुप् च आद्या काली प्रकीर्तिता। मायाबीजं बीजमिति दमाशक्तिरुदाहृता। क्रीं कीलकं काम्यसिद्धौ विनियोगः प्रकीर्तितः। ह्रीं माद्या मे शिरः पातु, श्रीं काली वदनं मम। हृदयं क्रीं पराशक्तिः पायात् कण्ठं परात्परा। नेत्रे पातु जगद्धात्री, कर्णौ रक्षतु शङ्करी। घ्राणं पातु महामाया, रसनां सर्वमङ्गला। दन्तान् रक्षतु कौमारी, कपोलौ कमलालया। ओष्ठधरौ क्षमा रक्षेत्, चिबुकं चारुहासिनी। ग्रीवां पायात् कुलेशानि, ककुत्पातु कृपामयी। द्वौ बाहौ बाहुदा रक्षेत्, करौ कैवल्यदायिनी। स्कन्धौ कपर्दिनी पातु, पृष्ठं त्रैलोक्यतारिणी। पार्श्वे पायादपर्णा मे, कटिं मे कमठासना। नाभौ पातु विशालाक्षी, प्रजास्थानं प्रभावती। ऊरू रक्षतु कल्याणी, पादौ मे पातु पार्वती। जय दुर्गावतु प्राणान्, सर्वाङ्गं सर्वसिद्धिदा। रक्षाहीनं तु यत्स्थानं, वर्जितं कवचेन च। तत्सर्वं मे सदा रक्षेत्, आद्या काली सनातनी। इति ते कथितं दिव्यं त्रैलोक्यविजयाभिधं। कवचं कालिका दिव्या आद्यायाः परमाद्भुतम्। पूजाकाले पठेद् यस्तु आद्याधिकृतमानसः। अथ श्रीशङ्कराचार्यविरचितं श्रीकालिकाष्टकम्। गलदरक्तमुण्डावलीकण्ठमाला, महोघोररावासु दंष्ट्राकराला। विवस्त्रा श्मशानालया मुक्तकेशी, महाकालकामाकुला कालिकेयं। भुजे वामयुग्मे शिरोषिं दधाना, वरं दक्षयुग्मे भयं वै तथैव। सुमध्यापि तुङ्गस्तनाभारनम्रा, लसद्रक्तसृक्कद्वया सुस्मितास्या। शवद्वन्द्वकर्णावतंसासु केशी, लसत्प्रेतपाणिं प्रयुक्तैककाञ्ची। शवाकारमञ्चाधिरूढा शिवाभिश्चतुर्दिक्षु शब्दायमानाभिरेजे। विरञ्च्यादिदेवास्त्रयस्ते गुणास्त्रीन्, समाराध्य कालीं प्रधाना बभूवुः। अनादिं सुरादिं मखादिं भवादिं, स्वरूपं त्वदीयं न विन्दन्ति देवाः। जगन्मोहिनीयं तु वाग्वादिनीयं, सुहृत्पोषिणी शत्रुसंहारणीयं। वचस्तम्भनीयं किमुच्चाटनीयं, स्वरूपं त्वदीयं न विन्दन्ति देवाः। इयं स्वर्गदात्री पुनः कल्पवल्ली, मनोजास्तु कामान् यथार्थं प्रकुर्यात्। तथा ते कृतार्था भवन्तीति नित्यं, स्वरूपं त्वदीयं न विन्दन्ति देवाः। सुरापानमत्तासु भक्तानुरक्ता, लसत्पूतचित्ते सदा विर्भवत्ते। जपध्यानपूजासुधा धौतपङ्का, स्वरूपं त्वदीयं न विन्दन्ति देवाः। चिदानन्दकन्दं हसन्मन्दमन्दं, शरच्चन्द्रकोटिप्रभापुञ्जबिम्बं। मुनीनां कवीनां हृदि द्योतयन्तं, स्वरूपं त्वदीयं न विन्दन्ति देवाः। महामेघकाली सुरक्तापि शुभ्रा, कदाचिद् विचित्राकृतिर्योगमाया।
न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विन्दन्ति देवाः क्षमस्वापराधं महागुप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विन्दन्ति देवाः यदि ध्यानयुक्तं पठिद् यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्मृते चापि मुक्तिः स्वरूपं त्वदीयं न विन्दन्ति देवाः। अथ श्री शैलपुत्री स्तोत्र। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहं शैलपुत्री कवचम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा। अथ श्री सिद्धकुंजिका स्तोत्र। शिव उवाच शृणुदेवी प्रवक्ष्यामि कुंजिका स्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनी। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी धाम धीं धूम धूर्जटिः पत्नी वां वीं ऊं वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं चं वीं दूं ऐं वीं हं शं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा शां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं
मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धि अरण्ये रोदनं यथा। श्री गणपति श्री काली श्री शैलपुत्री नवदुर्गा देव्यार्पणमस्तु। अथ श्री गणेश अथर्वशीर्षा। हरि ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूप। गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम्। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निसृद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवसकृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्या मनस्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं। ब्रह्माद्या वर्णं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति
स वैश्रवणोपमो भवति। यो लाजेर्यजति स यशोवान् भवति। स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते। स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। अथ श्री कालिका कवचम्। श्री सदाशिव उवाच कथितं परमं ब्रह्म प्रकृतेः स्तवनं महत्। आद्यायाः श्रीकालिकायाः कवचं शृणु साम्प्रतम्। त्रैलोक्यविजयस्यास्य कवचस्य ऋषिः शिवः छन्दोऽनुष्टुप् च आद्या काली प्रकीर्तिता। मायाबीजं बीजमिति रमाशक्तिरुदाहृता। क्रीं कीलकं काम्यसिद्धौ विनियोगः प्रकीर्तितः। ह्रीं माद्या मे शिरः पातु श्रीं काली वदनं मम। हृदयं क्रीं पराशक्तिः पायात् कण्ठं परात्परा। नेत्रे पातु जगद्धात्री कर्णौ रक्षतु शङ्करी। घ्राणं पातु महामाया रसनां सर्वमङ्गला। दन्तान् रक्षतु कौमारी कपोलौ कमलालया। ओष्ठधरौ क्षमा रक्षेत् चिबुकं चारुहासिनी। ग्रीवां पायात् कुलेशानि ककुत्पातु कृपामयी। द्वौ बाहौ बाहुदा रक्षेत् करौ कैवल्यदायिनी। स्कन्धौ कपर्दिनी पातु पृष्ठं त्रैलोक्यतारिणी। पार्श्वे पायादपर्णा मे कटिं मे कमठासना। नाभौ पातु विशालाक्षि प्रजास्थानं प्रभावती। ऊरू रक्षतु कल्याणी पादौ मे पातु पार्वती। जय दुर्गावतु प्राणान् सर्वाङ्गं सर्वसिद्धिदा। रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन च तत्सर्वं मे सदा रक्षेत् आद्या काली सनातनी। इति ते कथितं दिव्यं त्रैलोक्यविजयाभिधं कवचं कालिकादेव्या आद्यायाः परमाद्भुतम्। पूजाकाले पठेद् यस्तु आद्याधिकृतमानसः। अथ श्रीशङ्कराचार्यविरचितं श्रीकालिकाष्टकम्। गलदरक्तमुण्डावलीकण्ठमाला महोघोररावाशुदंष्ट्राकराला। विवस्त्रा श्मशानालया मुक्तकेशी महाकालकामाकुला कालिकेयम्। भुजे वामयुग्मे शिरोषिं दधाना वरं दक्षयुग्मे भयं वै तथैव। सुमध्यापि तुङ्गस्तनाभारनम्रा लसद्रक्तसृक्कद्वया सुस्मितास्या। शवद्वन्द्वकर्णावतंसाशु केशी लसत्प्रेतपाणिं प्रयुक्तैककाञ्ची। शवाकारमञ्चाधिरूढा शिवाभिश्चतुर्दिक्षु शब्दायमानाभिरेजे। विरञ्चादिदेवास्त्रयस्ते गुणास्त्रीन् समाराध्य कालीं प्रधाना बभूवुः। अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विन्दन्ति देवाः। जगन्मोहिनीयं तु वाग्वादिनीयं सुहृत्पोषिणी शत्रुसंहारणीयं। वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं न विन्दन्ति देवाः। इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थं प्रकुर्यात्। तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विन्दन्ति देवाः। सुरापानमत्तासु भक्तानुरक्ता लसत्पूतचित्ते सदा विर्भवत्ते। जपध्यानपूजासुधा धौतपङ्का स्वरूपं त्वदीयं न विन्दन्ति देवाः। चिदानन्दकन्दं हसन्मन्दमन्दं
शरच्चन्द्रकोटिप्रभापुञ्जबिम्बम् मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विन्दन्ति देवाः महामेघकालीषुरक्तापि शुभ्रा कदाचिद् विचित्राकृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विन्दन्ति देवाः क्षमस्वापराधं महागुप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विन्दन्ति देवाः यदि ध्यानयुक्तं पठेद् यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्मृते चापि मुक्तिः स्वरूपं त्वदीयं न विन्दन्ति देवाः। अथ श्री शैलपुत्री स्तोत्र। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहं शैलपुत्री कवचम्। ओङ्कारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूङ्कारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। अथ श्री सिद्धकुञ्जिका स्तोत्र। शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवि देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी धां धीं धूं धूर्जटिः पत्नी वां वीं ऊं वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं चं वीं दूं ऐं वीं हं शं
धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा शां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा श्रीगणपति श्रीकाली श्रीशैलपुत्री नवदुर्गा देव्यार्पणमस्तु। अथ श्री गणेश अथर्वशीर्षा हरिः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते
तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति सो वाग्मी भवति चतुर्थ्या मनस्नं जपति सो विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्या वर्णं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। अथ श्री कालिका कवचम्। श्री सदाशिव उवाच कथितं परमं ब्रह्म प्रकृतेः स्तवनं महत् आद्यायाः श्रीकालिकायाः कवचं शृणु साम्प्रतं त्रैलोक्यविजयस्यास्य कवचस्य ऋषिः शिवः छन्दोनुष्टुप् च आद्या काली प्रकीर्तिता मायाबीजं बीजमिति दमाशक्तिरुदाहृता क्रीं कीलकं काम्यसिद्धौ विनियोगः प्रकीर्तितः ह्रीं माद्या मे शिरः पातु श्रीं काली वदनं मम हृदयं क्रीं पराशक्तिः पायात् कण्ठं परात्परा नेत्रे पातु जगद्धात्री कर्णौ रक्षतु शङ्करी घ्राणं पातु महामाया रसनां सर्वमङ्गला दन्तान् रक्षतु कौमारी कपोलौ कमलालया ओष्ठधरौ क्षमा रक्षेत् चिबुकं चारुहासिनी ग्रीवां पायात् कुलेशानि ककुत्पातु कृपामयी द्वौ बाहौ बाहुदा रक्षेत् करौ कैवल्यदायिनी स्कन्धौ कपर्दिनी पातु पृष्ठं त्रैलोक्यतारिणी पार्श्वे पायादपर्णा मे कटिं मे कमठासना नाभौ पातु विशालाक्षि प्रजास्थानं प्रभावती ऊरू रक्षतु कल्याणी पादौ मे पातु पार्वती जय दुर्गावतु प्राणान् सर्वाङ्गं सर्वसिद्धिदा रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन च तत्सर्वं मे सदा रक्षेत् आद्या काली सनातनी इति ते कथितं दिव्यं त्रैलोक्यविजयाभिधं कवचं कालिका दिव्या आद्यायाः परमाद्भुतं पूजा काले पठेद् यस्तु आद्याधिकृतमानसः। अथ श्री शंकराचार्य विरचितं श्री कालिकाष्टकम्। गलदरक्तमुण्डावली कंठमाला महोघोररावासु दंष्ट्राकराला विवस्त्रा श्मशानालया मुक्तकेशी महाकालकामाकुला कालिकेयं भुजे वामयुग्मे शिरोषिं दधाना वरं दक्षयुग्मे भयं वै तथैव सुमध्यापि तुङ्गस्तना भारनम्रा लसद्रक्तसृक्कद्वया सुस्मितास्या शवद्वन्द्वकर्णावतंसासु केशी लसत्प्रेतपाणिं प्रयुक्तैककाञ्ची शवाकारमञ्चाधिरूढा शिवाभिश्चतुर्दिक्षु शब्दायमानाभिरेजे विरञ्चादिदेवास्त्रयस्ते गुणास्त्रीन् समाराध्यकालीं प्रधाना बभूवुः अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विन्दन्ति देवाः जगन्मोहिनीयं तु वाग्वादिनीयं सुहृत्पोषिणी शत्रुसंहारणीयं वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं न विन्दन्ति देवाः इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थं प्रकुर्यात् तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विन्दन्ति देवाः
शूरापानमत्तासु भक्तानुरक्ता लसत्पूतचित्ते सदा विर्भवत्ते जपध्यानपूजासुधा धौतपङ्का स्वरूपं त्वदीयं न विन्दन्ति देवाः चिदानन्दकन्दं हसन्मन्दमन्दं शरच्चन्द्रकोटिप्रभापुञ्जबिम्बं मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विन्दन्ति देवाः महामेघकालीषु शुभ्रा कदाचिद् विचित्राकृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विन्दन्ति देवाः क्षमस्वापराधं महागुप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विन्दन्ति देवाः यदि ध्यानयुक्तं पठिद् यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्मृते चापि मुक्तिः स्वरूपं त्वदीयं न विन्दन्ति देवाः। अथ श्री शैलपुत्री स्तोत्र। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहं शैलपुत्री कवचम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूंकारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वांगे सर्वसिद्धिफलप्रदा। अथ श्री सिद्धकुंजिका स्तोत्र। शिव उवाच शृणुदेवि प्रवक्ष्यामि कुंजिका स्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवि देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनी। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी धाम धीं धूम धूर्जटिः पत्नी वां वीं ऊं वागधीश्वरी
क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनि भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः अं कं चं टं तं पं यं चं वीं दूं ऐं वीं हं शं धिजाग्रं त्रोटय दीप्तं कुरु कुरु स्वाहा पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा शां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा श्रीगणपति श्रीकाली श्रीशैलपुत्री नवदुर्गादेव्यार्पणमस्तु अथ श्रीगणेश अथर्वशीर्षा हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निसृद्गायत्रीच्छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो
पापः अपापो भवति सर्वत्राधीयानुपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय नोदीयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनस्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्या वर्णं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। अथ श्री कालिका कवचम्। श्री सदाशिव उवाच कथितं परमं ब्रह्म प्रकृतेः स्तवनं महत् आद्यायाः श्रीकालिकायाः कवचं शृणु साम्प्रतं त्रैलोक्यविजयस्यास्य कवचस्य ऋषिः शिवः छन्दोनुष्टुप्देवता च आद्या काली प्रकीर्तिता मायाबीजं बीजमिति दमाशक्तिरुदाहृता क्रीं कीलकं काम्यसिद्धौ विनियोगः प्रकीर्तितः ह्रीं माद्या मे शिरः पातु श्रीं काली वदनं मम हृदयं क्रीं पराशक्तिः पायात् कण्ठं परात्परा नेत्रे पातु जगद्धात्री कर्णौ रक्षतु शङ्करी घ्राणं पातु महामाया रसनां सर्वमङ्गला दन्तान् रक्षतु कौमारी कपोलौ कमलालया ओष्ठधरौ क्षमा रक्षेत् चिबुकं चारुहासिनी ग्रीवां पायात् कुलेशानि ककुत्पातु कृपामयी द्वौ बाहौ बाहुदा रक्षेत् करौ कैवल्यदायिनी स्कन्धौ कपर्दिनी पातु पृष्ठं त्रैलोक्यतारिणी पार्श्वे पायादपर्णामे कटिं मे कमठासना नाभौ पातु विशालाक्षि प्रजास्थानं प्रभावती ऊरू रक्षतु कल्याणी पादौ मे पातु पार्वती जय दुर्गावतु प्राणान् सर्वाङ्गं सर्वसिद्धिदा रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन च तत्सर्वं मे सदा रक्षेत् आद्या काली सनातनी इति ते कथितं दिव्यं त्रैलोक्यविजयाभिधं कवचं कालिका दिव्या आद्यायाः परमाद्भुतं पूजाकाले पठेद् यस्तु आद्याधिकृतमानसः। अथ श्री शंकराचार्य विरचितं श्री कालिकाष्टकम्। गलदरक्तमुण्डावली कण्ठमाला महोघोररावासु दंष्ट्राकराला विवस्त्रा श्मशानालया मुक्तकेशी महाकालकामाकुला कालिकेयं भुजे वामयुग्मे शिरोषिं दधाना वरं दक्षयुग्मे भयं वै तथैव सुमध्यापि तुङ्गस्तनाभारनम्रा लसद्रक्तसृक्कद्वया सुस्मितास्या शवद्वन्द्वकर्णावतंसासु केशी लसत्प्रेतपाणिं प्रयुक्तैककाञ्ची शवाकारमञ्चाधिरूढा शिवाभिश्चतुर्दिक्षु शब्दायमानाभिरेजे विरञ्चादिदेवास्त्रयस्ते गुणास्त्रीन् समाराध्यकालीं प्रधाना बभूवुः अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विन्दन्ति देवाः जगन्मोहिनीयं तु वाग्वादिनीयं सुहृत्पोषिणी शत्रुसंहारणीयं वचस्तम्भनीयं किमुच्चाटनीयं
स्वरूपं त्वदीयं न विन्दन्ति देवाः इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थं प्रकुर्यात् तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विन्दन्ति देवाः शूरापानमत्तासु भक्तानुरक्ता लसत्पूतचित्ते सदा विर्भवत्ते जपध्यानपूजासुधा धौतपङ्का स्वरूपं त्वदीयं न विन्दन्ति देवाः चिदानन्दकन्दं हसन्मन्दमन्दं शरच्चन्द्रकोटिप्रभापुञ्जबिम्बं मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विन्दन्ति देवाः महामेघकालीसुरक्तापि शुभ्रा कदाचिद्विचित्राकृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विन्दन्ति देवाः क्षमस्वापराधं महागुप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विन्दन्ति देवाः यदि ध्यानयुक्तं पठेद् यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्मृते चापि मुक्तिः स्वरूपं त्वदीयं न विन्दन्ति देवाः अथ श्री शैलपुत्री स्तोत्र वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहं शैलपुत्री कवचम् ओङ्कारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूङ्कारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा अथ श्री सिद्धकुञ्जिका स्तोत्र शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत् न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवि देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम् अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं क्षं फट् स्वाहा नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै
ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चेचा भयदा नित्यं नमस्ते मन्त्ररूपिणी धाम धीम धूम धूर्जटिः पत्नी वाम वीम ऊम वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं सों मे शुभं कुरु हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः अं कं चं टं तं पं यं चं वीं दूं ऐं वीं हं शं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा शां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा श्रीगणपति श्रीकाली श्रीशैलपुत्री नवदुर्गा देव्यार्पणमस्तु। अथ श्री गणेश अथर्वशीर्षा हरिः ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः।
एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनस्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्। अथ श्री कालिका कवचम्। श्री सदाशिव उवाच कथितं परमं ब्रह्म प्रकृतेः स्तवनं महत् आद्यायाः श्रीकालिकायाः कवचं शृणु साम्प्रतं त्रैलोक्यविजयस्यास्य कवचस्य ऋषिः शिवः छन्दोनुष्टुप्देवता च आद्या काली प्रकीर्तिता मायाबीजं बीजमिति दमाशक्तिरुदाहृता क्रीं कीलकं काम्यसिद्धौ विनियोगः प्रकीर्तितः ह्रीं माद्या मे शिरः पातु श्रीं काली वदनं मम हृदयं क्रीं पराशक्तिः पायात् कण्ठं परात्परा नेत्रे पातु जगद्धात्री कर्णौ रक्षतु शङ्करी घ्राणं पातु महामाया रसनां सर्वमङ्गला दन्तान् रक्षतु कौमारी कपोलौ कमलालया ओष्ठधरौ क्षमा रक्षेत् चिबुकं चारुहासिनी ग्रीवां पायात् कुलेशानि ककुत्पातु कृपामयी द्वौ बाहौ बाहुदा रक्षेत् करौ कैवल्यदायिनी स्कन्धौ कपर्दिनी पातु पृष्ठं त्रैलोक्यतारिणी पार्श्वे पायादपर्णा मे कटिं मे कमठासना नाभौ पातु विशालाक्षि प्रजास्थानं प्रभावती ऊरू रक्षतु कल्याणी पादौ मे पातु पार्वती जय दुर्गावतु प्राणान् सर्वाङ्गं सर्वसिद्धिदा रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन च तत्सर्वं मे सदा रक्षेत् आद्या काली सनातनी इति ते कथितं दिव्यं त्रैलोक्यविजयाभिधं कवचं कालिका दिव्या आद्यायाः परमाद्भुतं पूजाकाले पठेद् यस्तु आद्याधिकृतमानसः। अथ श्रीशङ्कराचार्यविरचितं श्रीकालिकाष्टकम्। गलदरक्तमुण्डावलीकण्ठमाला महोघोररावासु दंष्ट्राकराला विवस्त्रा श्मशानालया मुक्तकेशी महाकालकामाकुला कालिकेयं भुजे वामयुग्मे शिरोषिं दधाना वरं दक्षयुग्मे भयं वै तथैव सुमध्यापि तुङ्गस्तनाभारनम्रा लसद्रक्तसृक्कद्वया सुस्मितास्या शवद्वन्द्वकर्णावतंसासु केशी लसत्प्रेतपाणिं प्रयुक्तैककाञ्ची शवाकारमञ्चाधिरूढा शिवाभिश्चतुर्दिक्षु शब्दायमानाभिरेजे विरञ्चादिदेवास्त्रयस्ते गुणास्त्रीन्
समाराध्यकालीं प्रधाना बभूवुः अनादिं शूरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विन्दन्ति देवाः जगन्मोहिनीयं तु वाग्वादिनीयं सुहृत्पोषिणी शत्रुसंहारणीयं वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं न विन्दन्ति देवाः इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थं प्रकुर्यात् तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विन्दन्ति देवाः शूरापानमत्तासु भक्तानुरक्ता लसत्पूतचित्ते सदा विर्भवत्ते जपध्यानपूजासुधा धौतपङ्का स्वरूपं त्वदीयं न विन्दन्ति देवाः चिदानन्दकन्दं हसन्मन्दमन्दं शरच्चन्द्रकोटिप्रभापुञ्जबिम्बं मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विन्दन्ति देवाः महामेघकालीसुरक्तापि शुभ्रा कदाचिद्विचित्राकृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विन्दन्ति देवाः क्षमस्वापराधं महागुप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विन्दन्ति देवाः यदि ध्यानयुक्तं पठिद् यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्मृते चापि मुक्तिः स्वरूपं त्वदीयं न विन्दन्ति देवाः अथ श्री शैलपुत्री स्तोत्र वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बनीं प्रथमदुर्गा त्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहं शैलपुत्री कवचम् ओङ्कारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीकारः पातु वदने लज्जारूपा महेश्वरी हूङ्कारः पातु हृदये तारिणी शक्तिः स्वधृता फट्कारः पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा अथ श्री सिद्धकुञ्जिका स्तोत्र शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत् न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवि देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम् अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे
ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः कैटभहारिण्यै नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणि। धां धीं धूं धूर्जटिः पत्नी वां वीं ऊं वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनि भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं चं वीं दूं ऐं वीं हं शं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा शां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा। श्रीगणपति श्रीकाली श्रीशैलपुत्री नवदुर्गा देव्यार्पणमस्तु।